ॐ श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्तिवन्तोष्टुयमानोऽप्यगुणो विभुर्विजयतेतरान् पूर्वार्धे कथितास्तुल्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र चुरादिप्रकरणं पठन्तः स्मः। प्रकरणस्य अस्माकं क्रमे तत्र विंशः पाठः गतपाठः प्रवृत्तः। अस्मिन् विंशे पाठे तत्र रोषे इति धातोः रूपाणि सर्वाण्यपि उक्तानि। तदनन्तरम् अयं धातुः रुट इति रूपेणापि कैश्चित् पठ्यते, अतः तथा पाठपक्षे अपि अस्माभिः रूपाणि उक्तानि। ततः डिपक्षेपे ष्टुपसमुच्छ्राये चितसञ्चेतने दशिदंशने दशिदर्शनदंशनयोः अत्र दश इत्यपि केचन पठन्ति। डपडिपसङ्घाते तत्रि कुटुम्बधारणे कुटुम्ब इति चान्द्राः नाम पृथक्तया अत्र कुटुम्बधातुमपि केचन पठन्ति। मत्रि गुप्तपरिभाषणे स्पशग्रहणसंश्लेषणयोः एते धातवः पठिताः। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। अकर्तृगामीति ननु दशिदंशने णिजभावे दंशति इति कथम्? आकुस्मीयत्वेन णिजभावेऽपि तमो दुर्वारत्वादित्यत आह आकुस्मीयमिति। दंशसंजसंजांशपि इति नलोपमाशङ्क्याः नलोपे सञ्जीति स्पशग्रहणेति अपस्पशता अतस्मृदृत्वर इति अभ्यासस्य अत्वम् इत्वापवादः इति एतावत्पर्यन्तः व्याख्याभागोऽपि पठितः। किञ्च चुरादिषु आकुस्मीयान् धातून् वयं पठन्तः स्मः। एते च आत्मनेपदिनः भवन्ति इति धातुपाठे उद्घोषितं वर्तते। एतावान् विचारः गते विंशे पाठे प्रवृत्तः। अधुना तावत् अस्मत्क्रमे तत्र पाठस्यास्य चुरादिप्रकरणस्यास्य एकविंशः पाठः आरब्धो भवति। अस्मिन् एकविंशे पाठे इदानीम् अस्माभिः अग्रिमः धातुः द्रष्टव्यः वर्तते। मूले पश्यामश्चेत् तर्जने इति तर्जनार्थकं धातुद्वयं भवति। तत्र तर्जधातोः णिचि सति तर्जि इति णन्तः धातुः भवति। तस्य रूपाणि लटि तर्जयते तर्जयेते तर्जयन्ते तर्जयसे तर्जयेथे तर्जयध्वे तर्जये तर्जयावहे तर्जयामहे। लिटि तर्जयान् चक्रे तर्जयान् चक्रिरे तर्जयान् चकृषे तर्जयान् चकृढ्वे तर्जयान् चक्रे तर्जयान् चकृवहे तर्जयान् चकृमहे। भुवः अनुप्रयोगे तर्जयां बभूव तर्जयां बभूवतुः तर्जयां बभूवुः तर्जयां बभूविध तर्जयां बभूवथुः तर्जयां बभूव। तर्जयां बभूव तर्जयां बभूविव तर्जयां बभूविम। असः अनुप्रयोगे तर्जयामास तर्जयामासतुः तर्जयामासुः तर्जयामासिथ तर्जयामासथुः तर्जयामास। तर्जयामास तर्जयामासिव तर्जयामासिम। ततः लुटि तर्जयिता तर्जयितारौ तर्जयितारः तर्जयितासे तर्जयितासाथे तर्जयिताध्वे तर्जयिताहे तर्जयितास्वहे तर्जयितास्महे। लृटि तर्जयिष्यते तर्जयिष्येते तर्जयिष्यन्ते तर्जयिष्यसे तर्जयिष्येथे तर्जयिष्यध्वे तर्जयिष्ये तर्जयिष्यावहे तर्जयिष्यामहे। लोटि
तर्जयतां तर्जयेतां तर्जयन्तां तर्जयस्व तर्जयेथां तर्जयध्वं तर्जये तर्जयै तर्जयावहै तर्जयामहै लङि अतर्जयता अतर्जयेताम् अतर्जयन्ता अतर्जयथाः अतर्जयेथाम् अतर्जयध्वम् अतर्जये अतर्जयावहि अतर्जयामहि विधिलिङि तर्जयेता तर्जयेयातां तर्जयेरन् तर्जयेथाः तर्जयेयाथां तर्जयेध्वं तर्जयेय तर्जयेवहि तर्जयेमहि आशीर्लिङि तर्जयीषीष्ट तर्जयीषीयास्तां तर्जयीषीरन् तर्जयीषीष्ठाः तर्जयीषीयास्थां तर्जयीषीढ्वं तर्जयीषीय तर्जयीषीवहि तर्जयीषीमहि लुङि अततर्जता अततर्जेताम् अततर्जन्ता अततर्जथाः अततर्जेथाम् अततर्जध्वम् अततर्जे अततर्जावहि अततर्जामहि लृङि अतर्जयिष्यत अतर्जयिष्येताम् अतर्जयिष्यन्ता अतर्जयिष्यथाः अतर्जयिष्येथाम् अतर्जयिष्यध्वम् अतर्जयिष्ये अतर्जयिष्यावहि अतर्जयिष्यामहि परस्मैपदपक्षे तु अत्र रूपाणि न भवन्ति यतोहि आकुस्मीयप्रकरणं प्रचलति चुरादौ अस्तु अग्रिमः धातुः भर्त्स अस्य ण्यन्तः भवति धातुः भर्त्सी अतः लटि भर्त्सयते भर्त्सयेते भर्त्सयन्ते भर्त्सयसे भर्त्सयेथे भर्त्सयध्वे भर्त्सये भर्त्सयावहे भर्त्सयामहे लिटि भर्त्सयान् चक्रे भर्त्सयान् चक्राथे भर्त्सयान् चक्रुढ्वे भर्त्सयान् चक्रिरे पुनः वदामि भर्त्सयान् चक्रे भर्त्सयान् चक्राते भर्त्सयान् चक्रिरे भर्त्सयान् चकृषे भर्त्सयान् चक्राथे भर्त्सयान् चक्रुढ्वे भर्त्सयान् चक्रे भर्त्सयान् चक्रुवहे भर्त्सयान् चक्रुमहे भुवः अनुप्रयोगे भर्त्सयां बभूव भर्त्सयां बभूवतुः भर्त्सयां बभूवुः भर्त्सयां बभूविथ भर्त्सयां बभूवथुः भर्त्सयां बभूव भर्त्सयां बभूव भर्त्सयां बभूविव भर्त्सयां बभूविम असः अनुप्रयोगे भर्त्सयामास भर्त्सयामासतुः भर्त्सयामासुः भर्त्सयामासिथ भर्त्सयामासथुः भर्त्सयामास भर्त्सयामासा भर्त्सयामासिव भर्त्सयामासिम लुटि भर्त्सयिता भर्त्सयितारौ भर्त्सयितारः भर्त्सयितासे भर्त्सयितासाथे भर्त्सयिताध्वे भर्त्सयिताहे भर्त्सयितास्वहे भर्त्सयितास्महे लृटि भर्त्सयिष्यते भर्त्सयिष्येते भर्त्सयिष्यन्ते भर्त्सयिष्यसे भर्त्सयिष्येथे भर्त्सयिष्यध्वे भर्त्सयिष्ये भर्त्सयिष्यावहे भर्त्सयिष्यामहे लोटि भर्त्सयतां भर्त्सयेतां भर्त्सयन्तां भर्त्सयस्व भर्त्सयेथां भर्त्सयध्वं भर्त्सयै भर्त्सयावहै भर्त्सयामहै लङि अभर्त्सयता अभर्त्सयेताम् अभर्त्सयन्त अभर्त्सयथाः अभर्त्सयेथाम् अभर्त्सयध्वम् अभर्त्सये अभर्त्सयावहि अभर्त्सयामहि विधिलिङि भर्त्सयेत भर्त्सयेयातां भर्त्सयेरन् भर्त्सयेथाः भर्त्सयेयाथां भर्त्सयेध्वं भर्त्सयेय भर्त्सयेवहि भर्त्सयेमहि आशीर्लिङि भर्त्सयीषीष्ट भर्त्सयीषीयास्तां भर्त्सयीषीरन् भर्त्सयीषीष्ठाः भर्त्सयीषीयास्थां भर्त्सयीषीढ्वं भर्त्सयीषीय भर्त्सयीषीवहि भर्त्सयीषीमहि लुङि अबभर्त्सता अबभर्त्सेताम् अबभर्त्सन्त अबभर्त्सथाः अबभर्त्सेथाम् अबभर्त्सध्वम् अबभर्त्से अबभर्त्सावहि अबभर्त्सामहि लृङि अभर्त्सयिष्यत अभर्त्सयिष्येताम् अभर्त्सयिष्यन्त अभर्त्सयिष्यथाः अभर्त्सयिष्येथाम् अभर्त्सयिष्यध्वम् अभर्त्सयिष्ये अभर्त्सयिष्यावहि अभर्त्सयिष्यामहि ततः अग्रे धातुः भवति बस्त गन्ध अर्दने तत्र अर्दनार्थकम् एतद् धातुद्वयं भवति तत्र बस्त इति धातुं
आदौ वयं पठामः। आम्, ण्यन्तः तत्र बस्ति इति धातुः भवति। अस्य लटि बस्तयते बस्तयेते बस्तयन्ते बस्तयसे बस्तयथे बस्तयेथे बस्तयध्वे बस्तये बस्तयावहे बस्तयामहे लिटि बस्तयां चक्रे बस्तयां चक्राते बस्तयां चक्रिरे बस्तयां चकृषे बस्तयां चक्राथे बस्तयां चकृढ्वे बस्तयां चक्रे बस्तयां चक्रुवहे बस्तयां चक्रुमहे। ततः भुवः अनुप्रयोगे बस्तयां बभूव बस्तयां बभूवतुः बस्तयां बभूवुः बस्तयां बभूविथ बस्तयां बभूवथुः बस्तयां बभूव बस्तयां बभूव बस्तयां बभूविव बस्तयां बभूविम। असः अनुप्रयोगे बस्तयामास बस्तयामासतुः बस्तयामासुः बस्तयामासिथ बस्तयामासतुः बस्तयामास बस्तयामास बस्तयामासिव बस्तयामासिम लुटि बस्तयिता बस्तयितारौ बस्तयितारः बस्तयितासे बस्तयितासाथे बस्तयिताद्वे बस्तयिताहे बस्तयितास्वहे बस्तयितास्महे लृटि बस्तयिष्यते बस्तयिष्येते बस्तयिष्यन्ते बस्तयिष्यसे बस्तयिष्येथे बस्तयिष्यध्वे बस्तयिष्ये बस्तयिष्यावहे बस्तयिष्यामहे। लोटि बस्तयतां बस्तयेतां बस्तयन्तां बस्तयस्व बस्तयेधां बस्तयध्वं बस्तयै बस्तयावहै बस्तयामहै लङि अबस्तयत अबस्तयेताम् अबस्तयन्त अबस्तयथाः अबस्तयेधाम् अबस्तयध्वम् अबस्तये अबस्तयावहि अबस्तयामहि विधिलिङि बस्तयेत बस्तयेयातां बस्तयेरन् बस्तयेथाः बस्तयेयाथां बस्तयेध्वं बस्तयेय बस्तयेवहि बस्तयेमहि आशीर्लिङि बस्तयीशीष्ट बस्तयीशीयास्तां बस्तयीशीरन् बस्तयीशीष्ठाः बस्तयीशीयास्थां बस्तयीशीध्वं बस्तयीशीय बस्तयीशीवहि बस्तयीशीमहि लुङि अबबस्तता अबबस्तेताम् अबबस्तन्त अबबस्तथाः अबबस्तेथाम् अबबस्तध्वम् अबबस्ते अबबस्तावहि अबबस्तामहि लृङि अबस्तयिष्यत अबस्तयिष्येताम् अबस्तयिष्यन्त अबस्तयिष्यथाः अबस्तयिष्येथाम् अबस्तयिष्यध्वम् अबस्तयिष्ये अबस्तयिष्यावहि अबस्तयिष्यामहि। ततः गन्धधातोः ण्यन्तः भवति धातुः बस्ति इति नैव गन्धि इति। तस्य लटि गन्धयते गन्धयेते गन्धयन्ते गन्धयसे गन्धयेथे गन्धयध्वे गन्धये गन्धयावहे गन्धयामहे लिटि गन्धयां चक्रे गन्धयां चक्राते गन्धयां चक्रिरे गन्धयां चकृषे गन्धयां चक्राथे गन्धयां चकृढ्वे गन्धयां चक्रे गन्धयां चक्रुवहे गन्धयां चक्रुमहे। भुवः अनुप्रयोगे गन्धयां बभूव गन्धयां बभूवतुः गन्धयां बभूवुः गन्धयां बभूविथ गन्धयां बभूवथुः गन्धयां बभूव गन्धयां बभूव गन्धयां बभूविव गन्धयां बभूविम। असः अनुप्रयोगे गन्धयामास गन्धयामासतुः गन्धयामासुः गन्धयामासिथ गन्धयामासथुः गन्धयामास गन्धयामास गन्धयामासिव गन्धयामासिम लुटि गन्धयिता गन्धयितारौ गन्धयितारः गन्धयितासि गन्धयितास्तः गन्धयितास्था गन्धयितास्मि गन्धयितास्वः गन्धयितास्मः लृटि गन्धयिष्यते गन्धयिष्येते गन्धयिष्यन्ते गन्धयिष्यसे गन्धयिष्येथे गन्धयिष्यध्वे गन्धयिष्ये गन्धयिष्यावहे गन्धयिष्यामहे लोटि गन्धयतां गन्धयेतां गन्धयन्तां गन्धयस्व गन्धयेथां गन्धयध्वं गन्धयै गन्धयावहै गन्धयामहै। ततः लङि अगन्धयता अगन्धयेताम् अगन्धयन्त अगन्धयथाः अगन्धयेथाम् अगन्धयध्वम् अगन्धये अगन्धयावहि अगन्धयामहि विधिलिङि गन्धयेत गन्धयेयातां गन्धयेरन् गन्धयेथाः गन्धयेयाथां गन्धयेध्वम् गन्धयेय गन्धयेवहि गन्धयेमहि आशीर्लिङि
गन्धयिषीष्टा गन्धयिषीयास्तां गन्धयिषीरन् गन्धयिषीष्ठाः गन्धयिषीयास्तां गन्धयिषीढ्वम् गन्धयिषीय गन्धयिषीवहि गन्धयिषीमहि। ततश्च लुङि अजगन्धता अजगन्धेताम् अजगन्धन्ता अजगन्धथाः अजगन्धेथाम् अजगन्धध्वम् अजगन्धे अजगन्धावहि अजगन्धामहि। लृङि अगन्धयिष्यता अगन्धयिष्येताम् अगन्धयिष्यन्त अगन्धयिष्यथाः अगन्धयिष्येथाम् अगन्धयिष्यध्वम् अगन्धयिष्ये अगन्धयिष्यावहे अगन्धयिष्यावहि अगन्धयिष्यामहि। अग्रे धातुः वर्तते विष्कहिंसायां, हिंसार्थकः एषः वर्तते। ण्यन्तः विष्कि इति भवति, अतः तत्र लटि विष्कयते विष्कयेते विष्कयन्ते विष्कयसे विष्कयेथे विष्कयध्वे विष्कये विष्कयावहे विष्कयामहे। लिटि विष्कयान् चक्रे विष्कयान् चक्राते विष्कयान् चक्रिरे विष्कयान् चकृषे विष्कयान् चक्राथे विष्कयान् चकृढ्वे विष्कयान् चक्रे विष्कयान् चकृवहे विष्कयान् चकृमहे। भुवः अनुप्रयोगे विष्कयां बभूव विष्कयां बभूवतुः विष्कयां बभूवुः विष्कयां बभूविध विष्कयां बभूवथुः विष्कयां बभूव विष्कयां बभूव विष्कयां बभूविव विष्कयां बभूविम। असः अनुप्रयोगे विष्कयामास विष्कयामासतुः विष्कयामासुः विष्कयामासिथ विष्कयामासथुः विष्कयामास विष्कयामास विष्कयामासिव विष्कयामासिम। लुटि परस्मैपदपक्षे नैव लुटि रूपाणि विष्कयिता विष्कयितारौ विष्कयितारः विष्कयितासि विष्कयितासे विष्कयितासाथे विष्कयिताध्वे विष्कयिताहे विष्कयितास्वहे विष्कयितास्महे। लृटि विष्कयिष्यते विष्कयिष्येते विष्कयिष्यन्ते विष्कयिष्यसे विष्कयिष्येथे विष्कयिष्यध्वे विष्कयिष्ये विष्कयिष्यावहे विष्कयिष्यामहे। लोटि विष्कयतां विष्कयेतां विष्कयन्तां विष्कयस्व विष्कयेथां विष्कयध्वम् विष्कयै विष्कयावहै विष्कयामहै। लङि अविष्कयता अविष्कयेताम् अविष्कयन्त अविष्कयथाः अविष्कयेथाम् अविष्कयध्वम् अविष्कये अविष्कयावहि अविष्कयामहि। विधिलिङि विष्कयेता विष्कयेयातां विष्कयेरन् विष्कयेथाः विष्कयेयाथां विष्कयेध्वम् विष्कयेया विष्कयेवहि विष्कयेमहि। आशीर्लिङि विष्कयिषीष्टा विष्कयिषीयास्तां विष्कयिषीरन् विष्कयिषीष्ठाः विष्कयिषीयास्तां विष्कयिषीढ्वम् विष्कयिषीय विष्कयिषीवहि विष्कयिषीमहि। लुङि अविविष्कता अविविष्कताम् अविविष्केताम् अविविष्कन्त अविविष्कथाः अविविष्केथाम् अविविष्कध्वम् अविविष्के अविविष्कावहि अविविष्कामहि। लृङि अविष्कयिष्यता अविष्कयिष्येताम् अविष्कयिष्यन्त अविष्कयिष्यथाः अविष्कयिष्येथाम् अविष्कयिष्यध्वम् अविष्कयिष्ये अविष्कयिष्यावहि अविष्कयिष्यामहि। अग्रे उच्यते हिष्क इत्येके केचन एतं धातुं हिष्क इति रूपेणापि पठन्ति। तथा चेत् हिष्कि इति ण्यन्तः भवति। तथा चेत् लटि हिष्कयते हिष्कयेते हिष्कयन्ते हिष्कयसे हिष्कयेथे हिष्कयध्वे हिष्कये हिष्कयावहे हिष्कयामहे। लिटि हिष्कयान् चक्रे हिष्कयान् चक्राते हिष्कयान् चक्रिरे हिष्कयान् चकृषे हिष्कयान् चक्राथे हिष्कयान् चकृढ्वे हिष्कयान् चक्रे हिष्कयान् चकृवहे हिष्कयान् चकृमहे। भुवः अनुप्रयोगे हिष्कयां बभूव हिष्कयां बभूवतुः हिष्कयां बभूवुः हिष्कयां बभूविध हिष्कयां बभूवथुः हिष्कयां बभूव हिष्कयां बभूव हिष्कयां बभूविव हिष्कयां बभूविम। असः अनुप्रयोगे हिष्कयामास हिष्कयामासतुः हिष्कयामासुः हिष्कयामासिथ हिष्कयामासथुः हिष्कयामास हिष्कयामास हिष्कयामासिव हिष्कयामासिम। लुटि
परस्मैपदपक्षे हिष्कयिता हिष्कयितारौ हिष्कयितारः हिष्कयितासि क्षन्तव्यः आत्मनेपदपक्षे एव भवन्ति रूपाणि अत्र हिष्कयिता हिष्कयितारौ हिष्कयितारः हिष्कयितासे हिष्कयितासाथे हिष्कयिताध्वे हिष्कयिताहे हिष्कयितास्वहे हिष्कयितास्महे लृटि हिष्कयिष्यते हिष्कयिष्येते हिष्कयिष्यन्ते हिष्कयिष्यसे हिष्कयिष्येथे हिष्कयिष्यध्वे हिष्कयिष्ये हिष्कयिष्यावहे हिष्कयिष्यामहे लोटि हिष्कयतां हिष्कयेतां हिष्कयन्तां हिष्कयस्व हिष्कयेथां हिष्कयध्वं हिष्कयै हिष्कयावहै हिष्कयामहै लङि अहिष्कयता अहिष्कयेताम् अहिष्कयन्ता अहिष्कयथाः अहिष्कयेथाम् अहिष्कयध्वम् अहिष्कये अहिष्कयावहि अहिष्कयामहि विधिलिङि हिष्कयेता हिष्कयेयातां हिष्कयेरन् हिष्कयेथाः हिष्कयेयाथां हिष्कयेध्वम् हिष्कयेया हिष्कयेवहि हिष्कयेमहि आशीर्लिङि हिष्कयीशीष्ट हिष्कयीषीयास्तां हिष्कयीषीरन् हिष्कयीशीष्ठाः हिष्कयीषीयास्थां हिष्कयीषीढ्वम् हिष्कयीषीय हिष्कयीषीवहि हिष्कयीषीमहि लुङि अजिहिष्कता अजिहिष्केताम् अजिहिष्कन्ता अजिहिष्कथाः अजिहिष्केथाम् अजिहिष्कध्वम् अजिहिष्के अजिहिष्कावहि अजिहिष्कामहि लृङि अहिष्कयिष्यता अहिष्कयिष्येताम् अहिष्कयिष्यन्ता अहिष्कयिष्यथाः अहिष्कयिष्येथाम् अहिष्कयिष्यध्वम् अहिष्कयिष्ये अहिष्कयिष्यावहि अहिष्कयिष्यामहि इति अस्य धातोः रूपाणि भवन्ति। अग्रे धातुः अस्ति निष्कपरिभाषणे परिभाषणार्थकः एषः अत्र ण्यन्तः निष्कि इति धातुः सम्पद्यते। अत्र प्रकृते स्तोः ष्टुनाष्टुः इति कुतो न प्रायः धातुपाठे निष्क इति सामर्थ्यादेव तत्र ष्टुत्वं न भवेत्। स्तोः ष्टुनाष्टुः नैव अहमेव भ्रान्तः। नकारशकारयोः संयोगः एव नास्ति, मध्ये इकारेण व्यवधानमस्ति खलु। अस्तु स्पष्टम्। लटि निष्कयते निष्कयेते निष्कयन्ते निष्कयसे निष्कयेथे निष्कयध्वे निष्कये निष्कयावहे निष्कयामहे लिटि निष्कयान् चक्रे निष्कयान् चक्राते निष्कयान् चक्रिरे निष्कयान् चकृषे निष्कयान् चक्राथे निष्कयान् चकृध्वे निष्कयान् चक्रे निष्कयान् चकृवहे निष्कयान् चकृमहे लिटि निष्कयां बभूव निष्कयां बभूवतु क्षन्तव्यः भुवः अनुप्रयोगे निष्कयां बभूव निष्कयां बभूवतुः निष्कयां बभूवुः निष्कयां बभूविथ निष्कयां बभूवथुः निष्कयां बभूव निष्कयां बभूव निष्कयां बभूविव निष्कयां बभूविम असः अनुप्रयोगे निष्कयामास निष्कयामासतुः निष्कयामासुः निष्कयामासिथ निष्कयामासथुः निष्कयामास निष्कयामास निष्कयामासिव निष्कयामासिम लुटि परस्मैपदपक्षे क्षन्तव्यः लुटि रूपाणि निष्कयिता निष्कयितारो निष्कयितारः निष्कयितासे निष्कयितासाथे निष्कयिताध्वे निष्कयिताहे निष्कयितास्वहे निष्कयितास्महे लृटि निष्कयिष्यते निष्कयिष्येते निष्कयिष्यन्ते निष्कयिष्यसे निष्कयिष्येथे निष्कयिष्यध्वे निष्कयिष्ये निष्कयिष्यावहे निष्कयिष्यामहे लोटि निष्कयतां निष्कयेतां निष्कयन्तां निष्कयस्व निष्कयेथां निष्कयध्वं निष्कयै निष्कयावहै निष्कयामहै लङि अनिष्कयता अनिष्कयेताम् अनिष्कयन्ता अनिष्कयथाः अनिष्कयेथाम् अनिष्कयध्वम् अनिष्कये अनिष्कयावहि अनिष्कयामहि विधिलिङि निष्कयेता निष्कयेतां निष्कयेरन् निष्कयेयातां निष्कयेरन् निष्कयेथाः निष्कयेयाथां निष्कयेध्वं निष्कयेया निष्कयेवहि निष्कयेमहि लुङि
नैव आशीर्लिङ्गि निष्कयिषीष्टनिष्कयिषीयास्तां निष्कयिषीरन् निष्कयिषीष्ठाः निष्कयिषीयास्तां निष्कयिषीढ्वं निष्कयिषीय निष्कयिषीवहि निष्कयिषीमहि लुङि अनिनिष्कता अनिनिष्केताम् अनिनिष्कन्ता अनिनिष्कथाः अनिनिष्केथाम् अनिनिष्कध्वम् अनिनिष्के अनिनिष्कावहि अनिनिष्कामहि लृङि अनिष्कयिष्यत अनिष्कयिष्येताम् अनिष्कयिष्यन्त अनिष्कयिष्यथाः अनिष्कयिष्येथाम् अनिष्कयिष्यध्वम् अनिष्कयिष्ये अनिष्कयिष्यावहि अनिष्कयिष्यामहि। ततः अग्रे धातुः भवति लाला ईप्सायाम् ईप्साचका इति वयं जानीमः। अस्तु, अत्र णिचि उपधः वृद्धौ लालि इति धातुः भवति। लटि लालयते लालयेते लालयन्ते लालयसे लालयेथे लालयध्वे लालये लालयावहे लालयामहे लिटि लालयाञ्चक्रे लालयाञ्चक्राते लालयाञ्चक्रिरे लालयाञ्चकृषे लालयाञ्चक्राथे लालयाञ्चकृढ्वे लालयाञ्चक्रे लालयाञ्चकृवहे लालयाञ्चकृमहे। भुवः अनुप्रयोगे लालयां बभूव लालयां बभूवतुः लालयां बभूवुः लालयां बभूविथ लालयां बभूवथुः लालयां बभूव लालयां बभूव लालयां बभूविव लालयां बभूविम। असः अनुप्रयोगे लालयामास लालयामासतुः लालयामासुः लालयामासिथ लालयामासथुः लालयामास लालयामास लालयामासिव लालयामासिम। लुटि लालयिता लालयितारौ लालयितारः लालयितासे लालयितासाथे लालयिताध्वे लालयिताहे लालयितास्वहे लालयितास्महे। लृटि लालयिष्यते लालयिष्येते लालयिष्यन्ते लालयिष्यसे लालयिष्येथे लालयिष्यध्वे लालयिष्ये लालयिष्यावहे लालयिष्यामहे। लोटि लालयतां लालयेतां लालयन्तां लालयस्व लालयेथां लालयध्वं लालयै लालयावहै लालयामहै। लङि अलालयता अलालयेताम् अलालयन्त अलालयथाः अलालयेथाम् अलालयध्वम् अलालये अलालयावहि अलालयामहि। विधिलिङि लालयेत लालयेयातां लालयेरन् लालयेथाः लालयेयाथां लालयेध्वं लालयेय लालयेवहि लालयेमहि। आशीर्लिङि लालयिषीष्ट लालयिषीयास्तां लालयिषीरन् लालयिषीष्ठाः लालयिषीयास्तां लालयिषीढ्वं लालयिषीय लालयिषीवहि लालयिषीमहि। लुङि अलीललता अलीललेताम् अलीललन्त अलीललथाः अलीललेथाम् अलीललध्वम् अलीलले अलीललावहि अलीललामहि। लृङि अलालयिष्यत अलालयिष्येताम् अलालयिष्यन्त अलालयिष्यथाः अलालयिष्येथाम् अलालयिष्यध्वम् अलालयिष्ये अलालयिष्यावहि अलालयिष्यामहि। अग्रे धातुः अस्ति कूणसङ्कोचे सङ्कोचनार्थकः एषः धातुः। तत्र णिचि कूणि इति धातुः सिद्धः भवति। लटि कूणयते कूणयेते कूणयन्ते कूणयसे कूणयेथे कूणयध्वे कूणये कूणयावहे कूणयामहे। लिटि कूणयाञ्चक्रे कूणयाञ्चक्राते कूणयाञ्चक्रिरे कूणयाञ्चकृषे कूणयाञ्चक्राथे कूणयाञ्चकृढ्वे कूणयाञ्चक्रे कूणयाञ्चकृवहे कूणयाञ्चकृमहे। भुवः अनुप्रयोगे कूणयां बभूव कूणयां बभूवतुः कूणयां बभूवुः कूणयां बभूविथ कूणयां बभूवथुः कूणयां बभूव कूणयां बभूव कूणयां बभूविव कूणयां बभूविम। असः अनुप्रयोगे कूणयामास कूणयामासतुः कूणयामासुः कूणयामासिथ कूणयामासथुः कूणयामास कूणयामास कूणयामासिव कूणयामासिम। लुटि कूणयिता कूणयितारौ कूणयितारः कूणयितासे कूणयितासाथे कूणयिताध्वे कूणयिताहे कूणयितास्वहे कूणयितास्महे। लृटि
कूणयिष्यते कूणयिष्येते कूणयिष्यन्ते कूणयिष्यसे कूणयिष्येथे कूणयिष्यध्वे कूणयिष्ये कूणयिष्यावहे कूणयिष्यामहे। लोटी। कूणयतां कूणयेतां कूणयन्तां कूणयस्व कूणयेथां कूणयध्वं कूणयै कूणयावहै कूणयामहै। लङि। अकूणयत अकूणयेताम् अकूणयन्त अकूणयथाः अकूणयेथाम् अकूणयध्वम् अकूणये अकूणयावहे अकूणयामहे। नैव अकूणयावहि अकूणयामहि। लं खलु। अस्तु। विधिलिङि। कूणयेत कूणयेयातां कूणयेरन् कूणयेथाः कूणयेयाथां कूणयेध्वं कूणयेय कूणयेवहि कूणयेमहि। आशीर्लिङि। कूणयिषीष्ट कूणयिषीयास्तां कूणयिषीरन् कूणयिषीष्ठाः कूणयिषीयास्तां कूणयिषीध्वं कूणयिषीय कूणयिषीवहि कूणयिषीमहि। लङि। अचूकुणत अचूकुणता अचूकुणयताम् अचूकुणन्त अचूकुणथाः अचूकुणयथाम् अचूकुणध्वम् अचूकुणे अचूकुणावहि अचूकुणामहि। लृङि। अकूणयिष्यत अकूणयिष्येताम् अकूणयिष्यन्त अकूणयिष्यथाः अकूणयिष्येथाम् अकूणयिष्यध्वम् अकूणयिष्ये अकूणयिष्यावहि अकूणयिष्यामहि। अग्रे धातुः भवति तूणपूरणे इति। अस्य लटि नाम ण्यन्तः भवति धातुः तूणी। अतः लटि तूणयति तूणयते तूणयेते तूणयन्ते तूणयसे तूणयेथे तूणयध्वे तूणये तूणयावहे तूणयामहे। लिटि। तूणयाञ्चक्रे तूणयाञ्चक्राते तूणयाञ्चक्रिरे तूणयाञ्चकृषे तूणयाञ्चक्राथे तूणयाञ्चकृड्वे तूणयाञ्चक्रे तूणयाञ्चकृवहे तूणयाञ्चकृमहे। भुवः अनुप्रयोगे तूणयां बभूव तूणयां बभूवतुः तूणयां बभूवुः तूणयां बभूविथ तूणयां बभूवथुः तूणयां बभूव तूणयां बभूव तूणयां बभूविव तूणयां बभूविम। असः अनुप्रयोगे तूणयामास तूणयामासतुः तूणयामासुः तूणयामासिथ तूणयामासथुः तूणयामास तूणयामास तूणयामासिव तूणयामासिम। लुटि। तूणयिता तूणयितारौ तूणयितारः तूणयितासि तूणयितासे तूणयितासाथे तूणयिताध्वे तूणयिताहे तूणयितास्वहे तूणयितास्महे। लृटि। तूणयिष्यते तूणयिष्येते तूणयिष्यन्ते तूणयिष्यसे तूणयिष्येथे तूणयिष्यध्वे तूणयिष्ये तूणयिष्यावहे तूणयिष्यामहे। लोटि। तूणयतां तूणयेतां तूणयन्तां तूणयस्व तूणयेथां तूणयध्वं तूणयै तूणयावहै तूणयामहै। लङि। अतूणयत अतूणयेताम् अतूणयन्त अतूणयथाः अतूणयेथाम् अतूणयध्वम् अतूणये अतूणयावहि अतूणयामहि। विधिलिङि। तूणयेत तूणयेयातां तूणयेरन् तूणयेथाः तूणयेयाथां तूणयेध्वं तूणयेय तूणयेवहि तूणयेमहि। आशीर्लिङि। तूणयिषीष्ट तूणयिषीयास्तां तूणयिषीरन् तूणयिषीष्ठाः तूणयिषीयास्तां तूणयिषीध्वं तूणयिषीय तूणयिषीवहि तूणयिषीमहि। लङि। अतुतूणत अतुतूणत अतुतूणेताम् अतुतूणन्त अतूतुणत कथम् अतूतुणत अतूतुणेताम् अतूतुणन्त अतूतुणः अतूतुणेताम् अतूतुणध्वम् अतूतुणे अतूतुणावहि अतूतुणामहि। लृङि। अतूणयिष्यत अतूणयिष्येताम् अतूणयिष्यन्त अतूणयिष्यथाः अतूणयिष्येथाम् अतूणयिष्यध्वम् अतूणयिष्ये अतूणयिष्यावहि अतूणयिष्यामहि। इति इमानि अत्र रूपाणि भवन्ति। अग्रे धातुः भवति भ्रूण आशाविशङ्कयोः। आशार्थकः विशङ्कार्थकश्च भवति। लिटि। भ्रूणि इति धातुः भवति क्षन्तव्य णिचि परतः भ्रूणि इति धातुः सम्पद्यते। तस्य लटि परस्मैपदपक्षे
क्षन्तव्यः, लटि तस्य रूपाणि भवन्ति। आम्, भ्रूणयते, भ्रूणयेते, भ्रूणयन्ते, भ्रूणयसे, भ्रूणयेथे, भ्रूणयध्वे, भ्रूणये, भ्रूणयावहे, भ्रूणयामहे। ततः लुटि नैव लिटि, भ्रूणयाञ्चक्रे, भ्रूणयाञ्चक्राते, भ्रूणयाञ्चक्रिरे, भ्रूणयाञ्चकृषे, भ्रूणयाञ्चक्राते, भ्रूणयाञ्चकृध्वे, भ्रूणयाञ्चक्रे, भ्रूणयाञ्चकृवहे, भ्रूणयाञ्चकृमहे। भुवः अनुप्रयोगे भ्रूणयां बभूव, भ्रूणयां बभूवतुः, भ्रूणयां बभूवुः, भ्रूणयां बभूविथ, भ्रूणयां बभूवथुः, भ्रूणयां बभूव, भ्रूणयां बभूव, भ्रूणयां बभूविव, भ्रूणयां बभूविम। असः अनुप्रयोगे भ्रूणयामास, भ्रूणयामासतुः, भ्रूणयामासुः, भ्रूणयामासिथ, भ्रूणयामासथुः, भ्रूणयामास, भ्रूणयामास, भ्रूणयामासिव, भ्रूणयामासिम। लुटि भ्रूणयिता, भ्रूणयितारौ, भ्रूणयितारः, भ्रूणयितासे, भ्रूणयितासाथे, भ्रूणयिताध्वे, भ्रूणयिताहे, भ्रूणयितास्वहे, भ्रूणयितास्महे। लृटि भ्रूणयिष्यते, भ्रूणयिष्येते, भ्रूणयिष्यन्ते, भ्रूणयिष्यसे, भ्रूणयिष्येथे, भ्रूणयिष्यध्वे, भ्रूणयिष्ये, भ्रूणयिष्यावहे, भ्रूणयिष्यामहे। लोटि भ्रूणयतां, भ्रूणयेतां, भ्रूणयन्तां, भ्रूणयस्व, भ्रूणयेथां, भ्रूणयध्वं, भ्रूणयै, भ्रूणयावहै, भ्रूणयामहै। ततः लङि अभ्रूणयता, अभ्रूणयेताम्, अभ्रूणयन्ता, अभ्रूणयथाः, अभ्रूणयेथाम्, अभ्रूणयध्वम्, अभ्रूणये, अभ्रूणयावहि, अभ्रूणयामहि। इति लङि भ्रूणयेता, भ्रूणयेयातां, भ्रूणयेरन्, भ्रूणयेथाः, भ्रूणयेयाथां, भ्रूणयेध्वं, भ्रूणयेय, भ्रूणयेवहि, भ्रूणयेमहि। आशीर्लिङ्गि भ्रूणयिषीष्ट, भ्रूणयिषीयास्तां, भ्रूणयिषीरन्, भ्रूणयिषीष्ठाः, भ्रूणयिषीयास्तां, भ्रूणयिषीढ्वं, भ्रूणयिषीय, भ्रूणयिषीवहि, भ्रूणयिषीमहि। लुङि अबुभ्रूणत्, अबुभ्रूणता, अबुभ्रूणता, अबुभ्रूणेताम्, अबुभ्रूणन्ता, अबुभ्रूणथाः, अबुभ्रूणेथाम्, अबुभ्रूणध्वम्, अबुभ्रूणे, अबुभ्रूणावहि, अबुभ्रूणामहि। लृङि अभ्रूणयिष्यत, अभ्रूणयिष्येताम्, अभ्रूणयिष्यन्त, अभ्रूणयिष्यथाः, अभ्रूणयिष्येथाम्, अभ्रूणयिष्यध्वम्, अभ्रूणयिष्ये, अभ्रूणयिष्यावहि, अभ्रूणयिष्यामहि। अग्रे धातुः भवति षठ श्लाघायां, श्लाघार्थकः एषः धातुः। णिचि लघुपद णिचि उपधः वृद्धौ च शाठी इति धातुः सिद्ध्यति। अस्य लटि शाठयति, शाठयतः, शाठयन्ति, शाठयसि, शाठयथः, शाठयथ, शाठयामि, शाठयावः, शाठयामः। क्षन्तव्यः, परस्मैपदी पदपक्षे तु रूपाणि न भवन्त्येव, आत्मनेपदिनः एव धातवः पठ्यमानाः सन्ति अस्माभिः आकुस्मीयाः। अतः शाठयते, शाठयेते, शाठयन्ते, शाठयसे, शाठयेथे, शाठयध्वे, शाठये, शाठयावहे, शाठयामहे इत्येव। लिटि शाठयाञ्चक्रे, शाठयाञ्चक्राते, शाठयाञ्चक्रिरे, शाठयाञ्चकृषे, शाठयाञ्चक्राथे, शाठयाञ्चकृध्वे, शाठयाञ्चक्रे, शाठयाञ्चकृवहे, शाठयाञ्चकृमहे। भुवः अनुप्रयोगे शाठयां बभूव, शाठयां बभूवतुः, शाठयां बभूवुः, शाठयां बभूविथ, शाठयां बभूवथुः, शाठयां बभूव, शाठयां बभूव, शाठयां बभूविव, शाठयां बभूविम। असः अनुप्रयोगे शाठयामास, शाठयामासतुः, शाठयामासुः, शाठयामासिथ, शाठयामासथुः, शाठयामास, शाठयामास, शाठयामासिव, शाठयामासिम। लुटि शाठयिता, शाठयितारौ, शाठयितारः, शाठयितासे, शाठयितासाथे, शाठयिताध्वे, शाठयिताहे, शाठयितास्वहे, शाठयितास्महे। लृटि शाठयिष्यते, शाठयिष्येते, शाठयिष्यन्ते, शाठयिष्यसे, शाठयिष्येथे, शाठयिष्यध्वे, शाठयिष्ये, शाठयिष्यावहे, शाठयिष्यामहे। लोटि शाठयतां, शाठयेतां, शाठयन्तां,
शाठयस्व शाठयेथां शाठयध्वं शाठयै शाठयावहै शाठयामहै लङि अशाठयत अशाठयेताम् अशाठयन्त अशाठयथाः अशाठयेथाम् अशाठयध्वम् अशाठये अशाठयावहि अशाठयामहि विधिलिङि शाठयेत शाठयेयातां शाठयेरन् शाठयेथाः शाठयेयाथां शाठयेध्वम् शाठयेय शाठयेवहि शाठयेमहि आशीर्लिङि शाठयिषीष्ट शाठयिषीयास्तां शाठयिषीरन् शाठयिषीष्ठाः शाठयिषीयास्तां शाठयिषीध्वम् शाठयिषीय शाठयिषीवहि शाठयिषीमहि लुङि अशीषठता अशीषठेताम् अशीषठन्त अशीषठथाः अशीषठेथाम् अशीषठध्वम् अशीषठे अशीषठावहि अशीषठामहि लृङि अशाठयिष्यत अशाठयिष्येताम् अशाठयिष्यन्त अशाठयिष्यथाः अशाठयिष्येथाम् अशाठयिष्यध्वम् अशाठयिष्ये अशाठयिष्यावहि अशाठयिष्यामहि ततः अग्रे धातुः भवति यक्षपूजायाम् इति अस्य लटि अस्य अणिचि यक्षि इति धातुः भवति उपधा वृद्धिप्रसङ्गः नास्ति यतोहि उपधावर्णस्तु अत्र ककारः न तु अकारः अस्तु लटि यक्षयते यक्षयेते यक्षयन्ते यक्षयसे यक्षयेथे यक्षयध्वे यक्षये यक्षयावहे यक्षयामहे लिटि यक्षयाञ्चक्रे यक्षयाञ्चक्रिरे यक्षयाञ्चक्रे यक्षयाञ्चक्राते यक्षयाञ्चक्रिरे यक्षयाञ्चकृषे यक्षयाञ्चक्राथे यक्षयाञ्चकृड्वे यक्षयाञ्चक्रे यक्षयाञ्चकृवहे यक्षयाञ्चकृमहे भुवः अनुप्रयोगे यक्षयां बभूव यक्षयां बभूवतुः यक्षयां बभूवुः यक्षयां बभूविथ यक्षयां बभूवथुः यक्षयां बभूव यक्षयां बभूव यक्षयां बभूविव यक्षयां बभूविम असः अनुप्रयोगे यक्षयामास यक्षयामासतुः यक्षयामासुः यक्षयामासिथ यक्षयामासथुः यक्षयामास यक्षयामास यक्षयामासिव यक्षयामासिम लुटि यक्षयिता यक्षयितारौ यक्षयितारः यक्षयितासे यक्षयितासाथे यक्षयिताध्वे यक्षयिताहे यक्षयितास्वहे यक्षयितास्महे लृटि यक्षयिष्यते यक्षयिष्येते यक्षयिष्यन्ते यक्षयिष्यसे यक्षयिष्येथे यक्षयिष्यध्वे यक्षयिष्ये यक्षयिष्यावहे यक्षयिष्यामहे लोटि यक्षयतां यक्षयेतां यक्षयन्तां यक्षयस्व यक्षयेथां यक्षयध्वं यक्षयै यक्षयावहै यक्षयामहै लङि अयक्षयत अयक्षयेताम् अयक्षयन्त अयक्षयथाः अयक्षयेथाम् अयक्षयध्वम् अयक्षये अयक्षयावहि अयक्षयामहि विधिलिङि यक्षयेत यक्षयेयातां यक्षयेरन् यक्षयेथाः यक्षयेयाथां यक्षयेध्वम् यक्षयेय यक्षयेवहि यक्षयेमहि आशीर्लिङि यक्षयीषीष्ट यक्षयीषीयास्तां यक्षयीषीरन् यक्षयीषीष्ठाः यक्षयीषीयास्तां यक्षयीषीध्वम् यक्षयीषीय यक्षयीषीवहि यक्षयीषीमहि लुङि अययक्षत अययक्षेताम् अययक्षन्त अययक्षथाः अययक्षेथाम् अययक्षध्वम् अययक्षे अययक्षावहि अययक्षामहि लृङि अयक्षयिष्यत अयक्षयिष्येताम् अयक्षयिष्यन्त अयक्षयिष्यथाः अयक्षयिष्येथाम् अयक्षयिष्यध्वम् अयक्षयिष्ये अयक्षयिष्यावहि अयक्षयिष्यामहि ततः अग्रे धातुः दृश्यते स्यमवितर्के इति अत्र णिचि उपधः वृद्धौ च स्यामि इति धातुः सिद्धो भवति अस्य लटि स्यामयते स्यामयेते स्यामयन्ते स्यामयसे स्यामयेथे स्यामयध्वे स्यामये स्यामयावहे स्यामयामहे लिटि श्यामयाञ्चक्रे श्यामयाञ्चक्राते श्यामयाञ्चक्रिरे श्यामयाञ्चकृषे
श्यामयां चक्राथे श्यामयां चक्रुड्ढे श्यामयां चक्रे श्यामयां चक्रुवहे श्यामयां चक्रुमहे। भुवः अनुप्रयोगे श्यामयां बभूव श्यामयां बभूवतुः श्यामयां बभूवुः श्यामयां बभूव श्यामयां बभूवित्थ श्यामयां बभूवथुः श्यामयां बभूव श्यामयां बभूव श्यामयां बभूविव श्यामयां बभूविम। असः अनुप्रयोगे श्यामयामास श्यामयामासतुः श्यामयामासुः श्यामयामासिथ श्यामयामासथुः श्यामयामास श्यामयामास श्यामयामासिव श्यामयामासिम। लुटि श्यामयिता श्यामयितारौ श्यामयितारः श्यामयितासि श्यामयितास्थः श्यामयितास्थ श्यामयितास्मि श्यामयितास्वः श्यामयितास्मः। लृटि श्यामयिष्यते श्यामयिष्येते श्यामयिष्यन्ते श्यामयिष्यसे श्यामयिष्येथे श्यामयिष्यध्वे श्यामयिष्ये श्यामयिष्यावहे श्यामयिष्यामहे। लोटि श्यामयतां श्यामयेतां श्यामयन्तां श्यामयस्व श्यामयेथां श्यामयध्वं श्यामयै श्यामयावहै श्यामयामहै। लङि अस्यामयत अस्यामयेताम् अस्यामयन्त अस्यामयथाः अस्यामयेथाम् अस्यामयध्वम् अस्यामये अस्यामयावहि अस्यामयामहि। विधिलिङि श्यामयेत श्यामयेयातां श्यामयेयं श्यामयेथाः श्यामयेयाथां श्यामयेध्वं श्यामयेय श्यामयेवहि श्यामयेमहि। आशीर्लिङि श्यामयीशीष्ट श्यामयीषीयास्तां श्यामयीषीरन् श्यामयीशीष्ठाः श्यामयीषीयास्थां श्यामयीषीढ्वं श्यामयीषीय श्यामयीषीवहि श्यामयीषीमहि। लुङि असिस्मयत असिस्मयेताम् असिस्मयन्त असिस्मयथाः असिस्मयेथाम् असिस्मयध्वम् असिस्मये असिस्मयावहि असिस्मयामहि। षोपदेशः धातुः नास्ति इति कृत्वा षत्वमपि अत्र न भवति। लृङि अस्यामयिष्यत अस्यामयिष्येताम् अस्यामयिष्यन्त अस्यामयिष्यथाः अस्यामयिष्येथाम् अस्यामयिष्यध्वम् अस्यामयिष्ये अस्यामयिष्यावहि अस्यामयिष्यामहि इति इमानि अत्र रूपाणि भवन्ति। अग्रे धातुः अस्ति गूर उद्यमने उद्यमनार्थकः धातुः अस्ति। अत्र व्याख्याता कथयति अयं दीर्घोपधः गूरयते तुदादौ तु गुरी उद्यमने इति ह्रस्वोपधः दिवादौ तु धूरी गूरी हिंसागत्योः इति दीर्घोपध एव इति केचित् ह्रस्वोपध इत्यन्ये एवं खलु इति गूरधातुसन्दर्भे कञ्चन विशेषम् उक्तवान्। अत्र ण्यन्तः गूरि इति धातुः भवति। अस्य लटि गूरयते गूरयेते गूरयन्ते गूरयसे गूरयेथे गूरयध्वे गूरये गूरयावहे गूरयामहे। लिटि गूरयाञ्चक्रे गूरयाञ्चक्राते गूरयाञ्चक्रिरे गूरयाञ्चकृषे गूरयाञ्चक्राथे गूरयाञ्चक्रुड्ढे गूरयाञ्चक्रे गूरयाञ्चक्रुवहे गूरयाञ्चक्रिमहे। भुवि नाम भुवः अनुप्रयोगे गूरयां बभूव गूरयां बभूवतुः गूरयां बभूवुः गूरयां बभूविथ गूरयां बभूवथुः गूरयां बभूव गूरयां बभूव गूरयां बभूविव गूरयां बभूविम। असः अनुप्रयोगे गूरयामास गूरयामासतुः गूरयामासुः गूरयामासिथ गूरयामासथुः गूरयामास गूरयामास गूरयामासिव गूरयामासिम। लुटि गूरयिता गूरयितारौ गूरयितारः गूरयितासे गूरयितासाथे गूरयिताध्वे गूरयिताहे गूरयितास्वहे गूरयितास्महे। लृटि गूरयिष्यते गूरयिष्येते गूरयिष्यन्ते गूरयिष्यसे गूरयिष्येथे गूरयिष्यध्वे गूरयिष्ये गूरयिष्यावहे गूरयिष्यामहे। लोटि गूरयतां गूरयेतां गूरयन्तां गूरयस्व गूरयेथां गूरयध्वं
गूरयै गूरयावहै गूरयामहे। लङि अगूरयत अगूरयेताम् अगूरयन्ता अगूरयथाः अगूरयेथाम् अगूरयध्वम् अगूरये अगूरयावहि अगूरयामहि। विधिलिङि गूरयेत गूरयेयातां गूरयेरन् गूरयेथाः गूरयेयाथां गूरयेध्वम् गूरयेय गूरयेवहि गूरयेमहि। आशीर्लिङि गूरयीषीष्ट गूरयीषीयास्तां गूरयीषीरन् गूरयीषीष्ठाः गूरयीषीयास्थां गूरयीषीढ्वम् गूरयीषीय गूरयीषीवहि गूरयीषीमहि। लुङि अजूगुरत अजूगुरेताम् अजूगुरन्ता अजूगुरथाः अजूगुरेथाम् अजूगुरध्वम् अजूगुरे अजूगुरावहि अजूगुरामहि। लृङि अगूरयिष्यत अगूरयिष्येताम् अगूरयिष्यन्ता अगूरयिष्यथाः अगूरयिष्येथाम् अगूरयिष्यध्वम् अगूरयिष्ये अगूरयिष्यावहि अगूरयिष्यामहि। अग्रे धातुः अस्ति श्याम लक्ष आलोचने। तत्र आलोचनार्थकः अयम्। तत्र श्याम इति धातोः विषये कथयामः। आदौ तत्र अग्रे कथयन् अस्ति मूले नान्ये मितो हेतौ इति पूर्वं पठितं खलु। इति मित्वनिषेधः नाम मित्तुं न भवति इति। कस्य श्याम इत्येतस्मिन् विषये इदम् उच्यमानम् अस्ति इति चिन्तयामि। यतोहि अमन्तत्वम् अस्य वर्तते, अमन्तत्वात् तत्र मित्वं प्राप्तं भवति, परन्तु तस्य मित्वस्य नान्ये मितो हेतौ इत्यनेन निषेधः जायते। अतः मितां ह्रस्वः इति ह्रस्वो न भवति इति विवेकः। अतः श्यामि इति सिद्ध्यति। तस्य लटि शामयते शामयेते शामयन्ते शामयसे शामयेथे शामयध्वे शामये शामयावहे शामयामहे। लिटि शामयाञ्चक्रे शामयाञ्चक्राते शामयाञ्चक्रिरे शामयाञ्चकृषे शामयाञ्चक्राथे शामयाञ्चकृढ्वे शामयाञ्चक्रे शामयाञ्चकृवहे शामयाञ्चकृमहे। ततः भुवः अनुप्रयोगे शामयां बभूव शामयां बभूवतुः शामयां बभूवुः शामयां बभूविथ शामयां बभूवथुः शामयां बभूव शामयां बभूव शामयां बभूविव शामयां बभूविम। असः अनुप्रयोगे शामयामास शामयामासतुः शामयामासुः शामयामासिथ शामयामासथुः शामयामास शामयामास शामयामासिव शामयामासिम। लुटि शामयिता शामयितारु शामयितारः शामयितासे शामयितासाथे शामयिताध्वे शामयिताहे शामयितास्वहे शामयितास्महे। लृटि शामयिष्यते शामयिष्येते शामयिष्यन्ते शामयिष्यसे शामयिष्येथे शामयिष्यध्वे शामयिष्ये शामयिष्यावहे शामयिष्यामहे। लोटि शामयतां शामयेतां शामयन्तां शामयस्व शामयेथां शामयध्वं शामयै शामयावहै शामयामहै। लङि अशामयत अशामयेताम् अशामयन्ता अशामयथाः अशामयेथाम् अशामयध्वम् अशामये अशामयावहि अशामयामहि। विधिलिङि शामयेत शामयेयातां शामयेरन् शामयेथाः शामयेयाथां शामयेध्वम् शामयेय शामयेवहि शामयेमहि। आशीर्लिङि शामयीषीष्ट शामयीषीयास्तां शामयीषीरन् शामयीषीष्ठाः शामयीषीयास्थां शामयीषीढ्वम् शामयीषीय शामयीषीवहि शामयीषीमहि। ततः लुङि अत्र रूपाणि भवन्ति अशीशमता अशीशमेताम् अशीशमन्ता अशीशमथाः अशीशमेथाम् अशीशमध्वम्
अशीशमे अशीशमावहि अशीशमामहि लृङि अशामयिष्यत अशामयिष्येताम् अशामयिष्यन्त अशामयिष्यथाः अशामयिष्येथाम् अशामयिष्यध्वम् अशामयिष्ये अशामयिष्यावहि अशामयिष्यामहि। अग्रे अस्मिन्नेव अर्थे लक्ष इति धातुः अस्ति। अस्य णिचि लक्षि इति धातुः सम्पद्यते ण्यन्तः। अत्र लटि लक्षयते लक्षयेते लक्षयन्ते लक्षयसे लक्षयेथे लक्षयध्वे लक्षये लक्षयावहे लक्षयामहे। लिटि लक्षयाञ्चक्रे लक्षयाञ्चक्राते लक्षयाञ्चक्रिरे लक्षयाञ्चकृषे लक्षयाञ्चक्राथे लक्षयाञ्चकृढ्वे लक्षयाञ्चक्रे लक्षयाञ्चक्रुवहे लक्षयाञ्चकृमहे। भुवि भुवि लिटि लक्षयां बभूव लक्षयां बभूवतुः लक्षयां बभूवुः लक्षयां बभूविथ लक्षयां बभूवथुः लक्षयां बभूव लक्षयां बभूव लक्षयां बभूविव लक्षयां बभूविम। असः अनुप्रयोगे लक्षयामास लक्षयामासतुः लक्षयामासुः लक्षयामासिथ लक्षयामासथुः लक्षयामास लक्षयामास लक्षयामासिव लक्षयामासिम। ततः लुटि लक्षयिता लक्षयितारौ लक्षयितारः लक्षयितासे लक्षयितासाथे लक्षयिताध्वे लक्षयिताहे लक्षयितास्वहे लक्षयितास्महे। लृटि लक्षयिष्यते लक्षयिष्येते लक्षयिष्यन्ते लक्षयिष्यसे लक्षयिष्येथे लक्षयिष्यध्वे लक्षयिष्ये लक्षयिष्यावहे लक्षयिष्यामहे। लोटि लक्षयतां लक्षयेतां लक्षयन्तां लक्षयस्व लक्षयेथां लक्षयध्वं लक्षयै लक्षयावहै लक्षयामहै। लङि अलक्षयत अलक्षयताम् अलक्षयन्त नैव अलक्षयत अलक्षयेताम् अलक्षयन्त अलक्षयथाः अलक्षयेथाम् अलक्षयध्वम् अलक्षये अलक्षयावहि अलक्षयामहि। विधिलिङि लक्षयेत लक्षयेयातां लक्षयेरन् लक्षयेथाः लक्षयेयाथां लक्षयेध्वं लक्षयेय लक्षयेवहि लक्षयेमहि। आशीर्लिङि लक्षयिषीष्ट लक्षयिषीयास्तां लक्षयिषीरन् लक्षयिषीष्ठाः लक्षयिषीयास्तां लक्षयिषीढ्वं लक्षयिषीय लक्षयिषीवहि लक्षयिषीमहि। लुङि अललक्षत अललक्षेताम् अललक्षन्त अललक्षथाः अललक्षेथाम् अललक्षध्वम् अललक्षे अललक्षावहि अललक्षामहि। लृङि अलक्षयिष्यत अलक्षयिष्येताम् अलक्षयिष्यन्त अलक्षयिष्यथाः अलक्षयिष्येथाम् अलक्षयिष्यध्वम् अलक्षयिष्ये अलक्षयिष्यावहि अलक्षयिष्यामहि। अग्रे धातुः भवति कुत्स अवक्षेपणे। अस्य ण्यन्तः कुत्सि इति धातुः भवति। अतः लटि कुत्सयते कुत्सयेते कुत्सयन्ते कुत्सयसे कुत्सयेथे कुत्सयध्वे कुत्सये कुत्सयावहे कुत्सयामहे। लिटि कुत्सयाञ्चक्रे कुत्सयाञ्चक्राते कुत्सयाञ्चक्रिरे कुत्सयाञ्चकृषे कुत्सयाञ्चक्राथे कुत्सयाञ्चकृढ्वे कुत्सयाञ्चक्रे कुत्सयाञ्चकृवहे कुत्सयाञ्चकृमहे। लिटि भुवि कुत्सयां बभूव कुत्सयां बभूवतुः कुत्सयां बभूवुः कुत्सयां बभूविथ कुत्सयां बभूवथुः कुत्सयां बभूव कुत्सयां बभूव कुत्सयां बभूविव कुत्सयां बभूविम। लिटि असि कुत्सयामास कुत्सयामासतुः कुत्सयामासुः कुत्सयामासिथ कुत्सयामासथुः कुत्सयामास कुत्सयामास कुत्सयामासिव कुत्सयामासिम। लुटि कुत्सयिता कुत्सयितारौ कुत्सयितारः कुत्सयितास्ये कुत्सयितासाथे कुत्सयिताध्वे कुत्सयिताहे कुत्सयिताहे कुत्सयितास्वहे कुत्सयितास्महे। लृटि कुत्सयिष्यते कुत्सयिष्येते कुत्सयिष्यन्ते कुत्सयिष्यसे कुत्सयिष्येथे कुत्सयिष्यध्वे कुत्सयिष्ये कुत्सयिष्यावहे कुत्सयिष्यामहे। लोटि कुत्सयतां कुत्सयेतां कुत्सयन्तां कुत्सयस्व कुत्सयेथां कुत्सयध्वं कुत्सयै कुत्सयावहै कुत्सयामहै। लङि अकुत्सयत अकुत्सयेताम् अकुत्सयन्त अकुत्सयथाः अकुत्सयेथाम् अकुत्सयध्वम् अकुत्सये अकुत्सयावहि अकुत्सयामहि। विधिलिङि कुत्सयेत कुत्सयेयातां कुत्सयेरन् कुत्सयेथाः कुत्सयेयाथां कुत्सयेध्वं कुत्सयेय कुत्सयेवहि कुत्सयेमहि। आशीर्लिङि कुत्सयिषीष्ट कुत्सयिषीयास्तां कुत्सयिषीरन् कुत्सयिषीष्ठाः कुत्सयिषीयास्तां कुत्सयिषीढ्वं
कुत्सयीषीय कुत्सयीषीवहि कुत्सयीषीमहि लुङि अचुकुत्सत अचुकुत्सेताम् अचुकुत्सन्त अचुकुत्सथाः अचुकुत्सेथाम् अचुकुत्सध्वम् अचुकुत्से अचुकुत्सावहि अचुकुत्सामहि लृङि अकुत्सयिष्यत अकुत्सयिष्येताम् अकुत्सयिष्यन्त अकुत्सयिष्यथाः अकुत्सयिष्येथाम् अकुत्सयिष्यध्वम् अकुत्सयिष्ये अकुत्सयिष्यावहि अकुत्सयिष्यामहि इति कुत्स इति धातोः रूपाणि भवन्ति। अद्यतनपाठः अत्रैव उपसंह्रियते। श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टुयमानोऽप्यगुणो विभुर्विजयतेतराम् पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च चुरादिप्रकरणस्यास्य अस्माकं क्रमे एषः एकविंशः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवेभ्यः।